श्रीराम हृदयम् ततो राम स्वयं प्राह हनुमन्तमुपस्थितम् शृणु तत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम् आकाशस्य यथा भेदः त्रिविधो दृश्यते महान् जलाशये महाकाशः तदवच्छिन्न एव हि प्रतिबिम्बाख्यमपरम् दृश्यते त्रिविधम् नभः बुद्ध्यवच्छिन्न चैतन्यम् एकम् पूर्णमथापरम् आभासस्त्वपरम् बिम्ब भूतमेवम् त्रिधा चितिः साभासबुद्धेः कर्तृत्वम् अविच्छिन्ने विकारिणे साक्षिण्यारोप्यते भ्रान्त्या जीवत्वम् च तथा बुधैः आभासस्तु मृषा बुद्धिः अविद्या कार्यमुच्यते अविच्छिन्नम् तु तद्ब्रह्म विच्छेदस्तु विकल्पतः अविच्छिन्नस्य पूर्णेन एकत्वम् प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानम् यदोत्पन्नम् महावाक्येन चात्मनोः तता विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानाम् हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानम् न च मोक्षः स्यात् तेषाम् जन्मशतैरपि इदम् रहस्यम् हृदयम् ममात्मनो मयैव साक्षात् कथितम् तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम्।